గోకులనందన గోవింద గోవింద హరి గోవింద గోకులనందన గోవింద కోరుకొండలవాడ వెంకటరమణ గోవింద. ఓం నమో వెంకటేశాయ. కళ్యాణోత్సవాన్ని కానీ పేరు నమోత్సవించుకున్నటువంటి గృహస్థులు వారి వారి ఇష్టదైవాన్ని మనసులో స్మరించుకుంటూ ఇప్పుడు చెప్పేటటువంటి సంకల్పాన్ని తిరిగి చెప్పాల్సిందిగా కోరుతున్నాం. శ్రేయకాంతాయ కళ్యాణ నిధయే నిధయేర్థినాం శ్రీవేంకట నివాసాయ శ్రీనివాసాయ తే నమః. హరి ఓం. శ్రీ గోవింద గోవింద గోవింద. అస్య శ్రీ భగవతో మహాపురుషస్య మహావిష్ణోః ఆజ్ఞయా ప్రవర్తమానస్య ఆద్య బ్రహ్మణః ద్వితీయ పరార్థే శ్వేతవరాహకల్పే వైవస్వత మన్వంతరే కలియుగే ప్రథమపాదే జంబూద్వీపే భారతవర్షే భరతఖండే శకాబ్దే మేరోః దక్షిణే పార్శ్వే అస్మిన్ వర్తమానే వ్యావహారిక శ్రీ ఆదివరాహ క్షేత్రే వెంకటాచలే అస్య దేవదేవస్య భగవతో నారాయణస్య శ్రియఃపతేః పురుషోత్తమస్య శ్రీభూమి నీలాసమేతస్య శ్రీ శ్రీనివాసస్వామినః కళ్యాణోత్సవం కర్మాంగం మమ. గృహస్థులు వారి యొక్క గోత్రాన్ని మనసులో స్మరించుకోండి. వారి పేరు, ధర్మపత్ని పేరు, కుటుంబ సభ్యుల పేర్లు, అందరి పేర్లు మనసులో స్మరించుకుంటూ వారి వారి కోరికల్ని ప్రార్థనల్ని స్వామివారికి విన్నవించుకోవాల్సింది. సహ కుటుంబానాం సహ పరివారాణాం సహ బాంధవానాం క్షేమస్థైర్య ధైర్య వీర్య విజయ అభయ ఆయు ఆరోగ్య ఐశ్వర్యాణం
అభివృద్ధ్యర్థం ఉత్తరోత్తర కైంకర్యాణం అభివృద్ధ్యర్థం శ్రీ శ్రీనివాస స్వామి కరుణ కటాక్ష వీక్షణ పరిపూర్ణ సిద్ధ్యర్థం లోకక్షేమార్థం కళ్యాణోత్సవం ఆచార్యముఖేన అహంకారేష్యే సర్వం శ్రీనివాసార్పణమస్తు. शुभानि वर्धन्तां वर्धन्तां शुभानि शाम्यन्तु घोराणि शाम्यन्तु अपान् शाम्यन्तु आयितयः
शुभानि वर्धन्तां शुभानि ओम मतो देवाहं तनोतो विष्णुर्चक्रमे पृथिव्या सप्तधामभिः इदं विष्णुर्चक्रमे त्रेधानि देवतं समूढमस्वागं सरे त्रीणि पदाचक्रमे विष्णुर्गोपादाभ्यः ततो धर्माणि धारयन्नि विष्णोः कर्माणि वसुदेतो वृतानि वसुते इन्द्रस्य जसखाः तद्विष्णोः परमं पदकं सदा पश्यन्ति सूर्यः दिवे वचक्षुरा ददौ तद्विप्रासोय वन्यवाजार्ध्रुवागं दस्सविन्दते विष्णोर्यत्परमं पदं द्रविणोदा द्रविणसस्तरस्य द्रविणोदा सरस्य प्रियंसते द्रविणोदा वीरदेशन्नो द्रविणोधाराः स्थितिर्घमायुः यत्पुण्यं नक्षत्रं तद्वत्करोतोपविशम् यदा वै सूर्योदयति अथ नक्षत्रं नयति यावत् तत्र सूर्यः गच्छेति यतद्हिण्यं पश्येति तावत् गुरुदत्कार्ये स्यात् पुण्याः एव कृते ओम भूः अथ विरोक्तमिष्टायामस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं स्थण्डिलपरिदेशनाश्रोत्तन्त्रवशत्तं शान्तत्वं स पुण्यावाचिनि पुण्यां ब्रवन्तोः ब्रवन्तु पुण्यां कर्मणोऽस्तु करुणा पुण्यां ब्रवन्तोः ब्रवन्तु पुण्यां कर्मणोऽस्तु करुणा पुण्यां ब्रवन्तोः ब्रवन्तु पुण्यां कर्मणोऽस्तु स्वस्तिनेन्द्रोक्तस्वास्तनपुषाश्वेदाः स्वस्ति नस्तार्क्ष्वारिष्णेमि स्वस्ति न बृहस्पति ददातु ओम भूवत् विरोक्तमिष्टायामस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं स्थण्डिलपरिवेशनाश्रोत्तन्त्रवशत्तं शान्तत्वं स पुण्यावाचिनि स्वस्तिं ब्रवन्तोः ब्रवन्तु कर्मणे स्वस्ति कर्मणा स्वस्तिं ब्रवन्तोः ब्रवन्तु कर्मणे स्वस्ति कर्मणा स्वस्ति ब्रवन्तोः ब्रवन्तु कर्मणे स्वस्ति वृद्ध्यास्माभिः नमसां सद्यां तन्देवं तद्धेन्नोऽस्तु अनुराधान् हविषावध्यन्तः शतञ्जीवें सदस्वीराः ओम भूवति विरोक्तमिष्टायामस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं स्थण्डिलपरिवेशनाश्रोत्तन्त्रवशत्तं शान्तत्वं स पुण्यावाचनकर्मे रुद्धिं ब्रवन्तोः ब्रवन्तु कर्मरुद्धतां कर्मरुद्धिं ब्रवन्तोः ब्रवन्तु कर्मरुद्धतां कर्मरुद्धिं ब्रवन्तोः ब्रवन्तु कर्मरुद्धतां वृद्धिः समृद्धिः पुण्यासमृद्धिः आपोहिष्ठामयोभोस्थानो ऊर्जेदातनां हेरणाय चक्षुषे योपस्वदमारदस्तस्य वार्यदेनः उषतीरिव मात्रः तस्मार्गमावो शिक्ष्याय जन्मधः आपो जनेधा जनः हिरण्यवर्णास्यः पावकायः जातः कच्छपाजाः सुन्दरः अग्निया गर्भन्धद्रैवरूपास्थान् आपसग्गस्याना भवन्तु पवमानस्वर्जनः पवित्रेण विदर्शिनिः यः पोतासवनात्मा पणन्तु महादेव जनाः पणन्तु मनवोधिया पणन्तु विश्वायवः जातवेदः पवित्रवते पवित्रेण पुनाहिमा शुक्रेण देवदिद्यते अग्ने कृत्वा कृतकुम्भरणु येन देवाः पवित्रेण आत्मानं प्रदेशाः तेन सहस्रधारेण पामान्यः पणन्तु मां प्राजापत्यं पवित्रं यतोऽद्यामुखं हिरण्मयं तेन ब्रह्म विदावयं पूतं ब्रह्म पुनीमहे इन्द्रस्सुनिति सहमाप्नातु सोमस्वस्तावरणसमीक्षाः यमो राजाः प्रवणाभिः पुनात्मा जातवेदामोर्जयन्त्वाप्नातु तच्छयोरावृणीमहे गाते यज्ञाय गाते यज्ञपदे दैवेः स्वस्तिरस्तनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जगातुभेषजं शन्नो अस्तद्पदेः षण्चतुष्पदे ओम शान्ति शान्ति शान्तिः प्राच्याहान्ति देवार्तिरामार्जयन्तां दक्षिणायां दिशमासाः पितरामार्जयन्तां प्रदीक्षाहान्ति शिखराः पशुवामार्जयन्तां उदीहेत्यां दिशा भोषधयो वनस्पतिमार्जयन्ताम् ऊर्ध्वायां यज्ञसंवत्सरो यज्ञपतिर्मार्जयन्तां उदोदराद्रे नागेभ्योमार्जयन्तां वास्तोऽस्पदे प्रजानि यस्मान् स्वावेशोऽनिमेव भवानः यत्तेमहे प्रजन्नो शस्यस्नेदुपदे षण्चतुष्पदे वास्तोऽस्पदे शक्मया सुमसदा ते सक्षीमयि शरण्या गातमत्याः आवक्ष्यमुदयगेवरन्नो यूयम्बादस्तस्तभिः सदानः अमीवः वास्तोऽस्पदे विश्वारूपाण्या विषन्ने सखा सेवयेदनः अनोरणीयान् महतामहीयानात्मा गुहायां नीतोऽस्यन्तः तमः कदम्बस्य द्वेदशोको धातुः प्रदारान् महिमानिमीशं सप्तः प्राणाः प्रवन्ति सप्ताः सप्ताच्च समिद सप्तविश्वाः सप्त इमे लोकाये शरन्ति प्राणा गुहास्यां निहिताः सप्त सप्त वरुणान्मा सक्सेनान्मा पुनः पाद्याचं समर्पयामि वरुणान्मा सक्सेनान्मा यथा भाषा गुरापारणि निवेदयामि ताम्बूलं समर्पयामि सुवर्णपुष्पदक्षिणां समर्पयामि शोभनार्थं क्षेमाय पुनरागमनाय च
छायामस्यां श्रीनिवासस्वामिनः वैवाहिकोत्कर्माङ्गं प्रतिसर देवतापूजां च करिष्ये। ओम षण्णोन्धत्तान्दुसर्जत्तां स्वयंभरग्रें तें ताया नागराजमावाहयामि सहस्रशमावाहयामि शेषमावाहयामि अनन्तमावाहयामि। प्रसरदेवताभ्यो नमः। इदमासनम् इदं पाद्यं समर्पयामि इदमर्घ्यं समर्पयामि इदमाच्यं समर्पयामि। सर्वोपचारार्थम् अक्षतान् समर्पयामि। हरि ओम। स्वस्ति नः वेदामश्विना भग स्वस्ति देवेर्नर्मणः स्वस्ति पूषां सुरोदातनः स्वस्ति द्यावाः पृथिवी सुचेतनाः स्वस्तेः वायुं बभ्रामहे सोमं स्वस्ति भुवनस्य स्पतिः बृहस्पतिं सर्वगणं स्वस्तेः स्वस्ति आदित्यासोः वन्दनः विश्वेः देवानोः अद्या स्वस्तेः वैश्वानरो वसुरग्निः स्वस्तेः देवाः वन्त्रिभुवः स्वस्तेः स्वस्ति नः रुद्रः पात्वं वसः स्वस्ति मित्रावरणा स्वस्ति पथ्येरेवती स्वस्ति इन्द्रश्चाग्निश्च स्वस्ति नः इति कृति स्वस्ति बन्धामनुचरेम सूर्या चन्द्रमसामिव पुनर्थताघ्नता जानता संगमेमहि स्वस्तेनन्तार्क्षमृष्टनेमिं महद्भूतं वायुसं देवतानाम् असुरघ्नमिन्द्रसखं समत्सु बृहद्दसोनामुवारुहेम अंहों च माङ्गिरा सञ्जयं च स्वस्त्यात्रेयं मनसा दाक्षं प्रेतपाणिशरणं प्रपद्ये स्वस्तं राधे स्वभयन्नोऽस्तु शुभगं शुभम्।
वैवाहिकोत्सकर्माङ्गम् आघारहोमकर्म ऋषे ओम यतोन्विन्द्रं स्वाहां शुद्धं शुद्धेन साम्नाः शुद्धैरुक्तैर्वाः रुद्धांशं शुद्धाशीर्वाहान्मुक्तु इन्द्रः शुद्धो नागे शुद्धः शुद्धा विरुद्धिः मयि देवाद्रेणमयजन्तामय्यातिरश्मीरेभूति देव्या होतारामहन्तपूर्वैरिष्टास्यां तनुवासुवीराः मह्ये जन्तव्यान् हव्याकूति सत्यां स्वाम्यस्तु येन मानिगाहं कथमच्चनाहं विश्वे देवासो अधिवोचतामि उद्धन्यमानमस्यामेध्यां पाप्मानं यजमानः सन्तु शिवानः सन्तु परिदक्षस्य सन्ना माता पृथिवी तोगसाता जातवेद भुवनश्रेते हिंसदुसर्जनश्यतेः अग्निमश्रद्धा दिव्यवाङ् शमी गर्भार्जनेन्व्योमि जातवेदः पुनस्तन् देवेभ्यो अव्यमनः प्रजानन्ने आयुः प्रजागमरिमस्माहृदेशस्रोदेदि अनोद्रोणे अग्नायाः विदे ज्ञानो वेदाति निहतास्तु वृषि तेन मनस्वा अनुमतेन मनस्वा सरस्तेन मनस्वा देहतप्रसवा ब्रह्मजज्ञानं ब्रह्मसाध्वीमस्रजा वेनावः बुद्ध्या मा सृष्टा सश्चान्मातस्वा ब्रह्माणमावाहयामि प्रजातिमावाहयामि पितामहमावाहयामि हिरण्यगर्भमावाहयामि ब्रह्मस्येदमासनं सोमो धेनुं सोमर्वन्तमा सोमो वीरं कर्मणि दातु साधन्यं त्रिकं सभेयं त्रिसरणं मेधा तस्मै सोमावाहयामि ज्ञानमावाहयामि इन्दुमावाहयामि चन्द्रमावाहयामि सोमस्येदमासनं ब्रह्मन् प्रोक्षिष्यामि प्रोक्षयज्ञं देवतावध्यतन्नागसविषयजमानोऽस्तु सप्तर्षीनागं सुतामित्रलोकस्तत्रयं यज्ञमयजमांसदेहि ओम प्रोक्ष सोम प्रोक्षिष्यामि प्रोक्षयज्ञं देवतावध्यतन्नागसविषयजमानोऽस्तु सप्तर्षीनागं सुतामित्रलोकस्तत्रयं यज्ञमयजमांसदेहि ओम प्रोक्ष पवित्रेः स्तो वैष्णव्येस्तो अग्नेः स्तो वायुभूतेस्तो विष्णोर्मनसा भूतेस्तु पवित्रं च पवित्रेः स्त वैष्णव्येस्त वैज्ञेः स्त वायुभूतेस्त विष्णुर्मनसा भूतेस्त अग्निस्त भावनेस्तः परसर पवित्रेः स्त वैष्णव्यो देवसवितपसपनात् छिद्रेण पवित्रेण सूर्यसरस्वती विष्णवे नमः विष्णोस्तुभोसि लक्ष्मणता विष्णोस्तुभोसि पश्चिमस्वधत्तान् देवेभ्यः विष्णोस्तुभोसि श्रुतासि घृतासि ध्रुवासि तारणासि वानस्पत्यो देवेभ्यः सन्दस्वा ब्रह्मण्डवा प्रणेष्यामि यजमानवातमिच्छा प्रणयज्ञं देवतावध्यतन्नागसविषे यजमानोऽस्तु सप्तर्षीनागं सुतामित्रलोकस्तत्रयं यज्ञमयजमांसदेहि ओम प्रणय सोमाप प्रणेष्यामि यजमानवातमिच्छा प्रणयज्ञं देवतावध्यतन्नागसविषे यजमानोऽस्तु सप्तर्षीनागं सुतामित्रलोकस्तत्रयं यज्ञमयजमांसदेहि ओम प्रणय सवः प्रणेतु सवः प्रणयत्वापो देवी प्रणयानि यज्ञं संसादयन्तनः दक्षप्रद ब्राह्मण तीर्थेन प्रजातिमावाहयं ब्रह्माणमावाहयं इन्द्रमावाहयम् अग्निमावाहयं सोममावाहयम् अग्निमावाहयं सोममावाहयामि अग्निशोममावाहयामि प्रजातिमावाहयं ब्रह्माणमावाहयं इन्द्रमावाहयं सोनावाहयं मर्तमावाहयं रुद्राणावाहयामि अपोस्पृशा ओम श्री महाविष्णुमावाहयामि बृहस्पतिमावाहयं मित्रमावाहयं वरुणमावाहयं ऐत्यानावाहयं विष्णुनामावाहयं पूषणमावाहयामि कक्षमावाहयं कक्ष सोममावाहयामि उपासनयज्ञमावाहयामि यज्ञेश्वान् देवानावाहयामि सर्वदेवानावाहयामि आज्यभागे प्रजापतिष्ठन्नपामि इन्द्रायष्ठन्नपामि अग्नेष्ठन्नपामि सोमायष्ठन्नपाग्नेष्ठन्नपामि सोमायष्ठन्नपामि अग्निशोमाहाभ्यान्यष्ठन्नपामि प्रजापतिष्ठन्नपामि ब्रह्मणेष्ठन्नपामि इन्द्रायष्ठन्नपामि सुभ्यायष्ठन्नपामि रुद्रायष्ठन्नपामि रुद्रेभ्यष्ठन्नपामि पौपस्पृश्य ओम श्री महाविष्णुवेष्ठन्नपामि मित्रायष्ठन्नपामि वरुणायष्ठन्नपामि आदित्येभ्यष्ठन्नपामि शुभ्यान्यष्ठन्नपामि पूष्णेष्ठन्नपामि कक्षायष्ठन्नपामि कक्षदेव सोमायष्ठन्नपामि उपयज्ञायष्ठन्नपामि ज्ञेभ्यो देवेभ्यो यष्ठन्नपामि आर्जन्त्रिप्रतिश्राम शरन्त्रिप्रतिश्राम ज्ञाज्योत्समित स्वाहा अमृतस्वारणमसि अन्तर्दमक्षान्तरतारादयः प्रतिष्ठारक्षप्रतिष्ठारादयः चिक्विस्वापनात् त्वच्छिद्रेण पवित्रेण वसोत्सुरसरस्वे स्वाहा वाक्पतिस्वापनात् त्वच्छिद्रेण पवित्रेण वसोत्सुरसरस्वे स्वाहा देवस्ता सवितापनात् त्वच्छिद्रेण पवित्रेण वसोत्सुरसरस्वे स्वाहा मूलाग्राभ्याङ्गतस्पर्शेत्वा अध्यक्ष अक्षतार्चितिर्विमामे ज्ञेष्ठगाधेन सन्ते काच शतञ्च सहस्रं च मध्यन्ताञ्च चापराध क्षेमामे ज्ञेष्ठगाधेन सन्तु षष्ठशतसहस्रान्नितमक्षयमर्भदमानय अयन्ति यद्मात्मा जातवेदस्तेनेद्धस्य वद्यजयस्मान् प्रिया पृष्ठब्रह्मोत्सेनान्नाद्येन समेधया
अस्मिन् औपासनादिगुण्डे ब्रह्मन् संविद्धम् आधास्ते आधस्वा समेधे स्वाहा वायुव्यादाग्नेयान्तं प्रजापतये स्वाहा नेत्यादेशानान्तं इन्द्राय स्वाहा अग्नेये स्वाहा सोमाय स्वाहा अग्निसोमाभ्याग स्वाहा प्रजापतये स्वाहा ब्रह्मणे स्वाहा इंद्राय स्वाहा वसुभ्य स्वाहा मरुद्भ्य स्वाहा रुद्रेभ्य स्वाहा अपोपस्पृश्य ओम श्री महाविष्णवे स्वाहा बृहस्पते स्वाहा मित्राय स्वाहा वरुणाय स्वाहा आदित्येभ्य स्वाहा सिद्धाग स्वाहा भूषणे स्वाहा कक्षाय स्वाहा कक्ष सोमाय स्वाहा औपासन यज्ञाय स्वाहा यज्ञदिष्वेभ्यो देवेभ्य स्वाहा सर्वदेवेभ्य स्वाहा ओम भू स्वाहा ओम भो स्वाहा ओम स्व स्वाहा ओम भूर्भुवः स्वः स्वाहा एतेन मुखस्थाः नमतेन मुखस्थाः सरस्तेन मुखस्थाः देवदूतः प्रासावीः ओम भूवतिवरकष्टायां स्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गम् आघार होमान्ते सर्वद्रव्ययातनात् प्रायश्चात्तम् अतो देवाय वैष्णवं होष्ये एतेन मनिस्वा नमतेन मनिस्वा सरस्तेन मनिस्वा देवदेवतः पुष्पः ओम मतो देवाहन्तरतो विष्णुचक्रमे पृथिव्या सप्तां विस्वाहा इदं विष्णुचक्रमे त्रयधान देवतं समूढमस्वां सुरे स्वाहा त्रीणि पदाचक्रमे विष्णुगोपादाभ्या तदधर्मान् धारयन् स्वाहा विष्णोः कर्माणि पश्येतो आवृतानि विश्वसि इन्द्रस्य जसखा स्वाहा तद्विष्णोः परमं पदं सदा प्रसन् सूर्यः दिवि वचक्षरादग् स्वाहा तद्विप्रासो पुण्यवोजार्ध्रभागं दत्सविन्दते विष्णोर्जत्रं पदग् स्वाहा ओम भू स्वाहा ओम भो स्वाहा ओम स्व स्वाहा ओम भूर्भुवः स्वः स्वाहा ऐतेन मुखस्थाः नमतेन मुखस्थाः सरस्तेन मुखस्थाः देवदूतः प्रासावीः చూడరే సకలము నెరిగిన సరసులే వీరు ఒకరికొకరి అన్యోన్యము చూడరే సకలము నెరిగిన సరసులే వీరు ఒకరికొకరి అన్యోన్యము చూడరే చలి చంద్రముఖము సిరుల నాయకుడు కలువల కన్నుల కడుజూచే చలి చంద్రముఖము సిరుల నాయకుడు కలువల కన్నుల కడుజూచే చెలువ సూర్య తేజపు పతిని మరలా చెలువ సూర్య తేజపు పతిని మరలా జలజాక్షంబుల సతియును జూచే జలజాక్షంబుల సతియును జూచే ఒకరికొకరి అన్యోన్యము చూడరే సకలము నెరిగిన సరసులే వీరు ఒకరికొకరి అన్యోన్యము చూడరే తారని బింబాధరితో రమణుడు కోరి చిలుక పలుకుల పలికే తారని బింబాధరితో రమణుడు కోరి చిలుక పలుకుల పలికే తోరపు మేఘపు తురుము విభునితో తోర
అంబరపు మేఘపు తురుము విభునితో ఆరయ మయూరయానయు బలికే ఆరయ మయూరయానయు బలికే ఒకరికొకరి అన్యోన్యము చూడరే సకలము నెరిగిన సరసులే వీరు ఒకరికొకరి అన్యోన్యము చూడరే పడతి దేహలత ప్రాణనాథుడిటు బొడలి చెమట చెరువుల తడిపే పడతి దేహలత ప్రాణనాథుడిటు ఒడలి చెమట చెరువుల తడిపే కడగిన శ్రీ వెంకటగిరిపతితో కడగిన శ్రీ వెంకటగిరిపతితో తడవి సింహ మధ్యయు నునగూడే తడవి సింహ మధ్యయు నునగూడే సమస్త వేదార్థ విజయ విఘ్నసే నమః శృతి స్మృతి నిధి పూర్ణం శాస్త్రకల్లోల సంకులం విష్ణు భక్తదకం శుద్ధం వందే శ్రీ విఘ్నోర్ణవం అథ భగవతో మహాపురుషస్య శ్రీమదాది నారాయణస్య అచింత్య పరిమిశక్త్య భ్రియమాణస్య మహాజలౌఘస్య మధ్యే పరిభ్రమణానాం అనేక కోటి బ్రహ్మాండానాం ఏకతమే పృథివ్యప్తేజ వాయువాకాశాహంకార महदव्यक्ताक्ष सप्तावृणीरावृते अस्मिन् महति ब्रह्माण्डे आधारशक्ति श्रीवराह गुर्मानन्दाष्टदिग्गजोपरि प्रतिष्ठितानाम् अतल वितल सतल नितल प्रतल महातल सातल तलातल सप्तपादाक्ष सप्तलोकानाम् ऊर्ध्वभागे भूलोक भोर्लोक सुवर्लोक महर्लोक जनालोक तपोलोक सत्यलोकाख्य षल्लोकानाम् अधोभागे महानारायमाणस्य फणिराजस्य शेषस्य सहस्रफणामणिमण्डलमण्डिते ऐरावत पुंडरीक वावन कुमरांजन पुष्पदंत सार्वभौम सुप्रतीकाख्याष्टदिग्दंड सुंडादंडोत्तंबिते अमरावती तेजावती संयमनी रक्षावती सिंधुमती गंधवत्यलकावती यशोवती इत्यष्टदेव विराजिते इंद्राग्नि यमनिरुते वर्णवायु कुबेरीशानाख्या अष्टलोक बालिक परिपालिते लोकालोक जलवलयिते लवनेक्षुसरा सर्पित क्षीर शुद्धारगाख्या सप्तान्नवमरुते जंबू प्लक्षकुचक्रंच सागरान्मणि पुष्कराकाख्या तप्तद्वीपद्वीपते माहेन्द्रमलय सहदृष्टमदृष्टमद्विन्द्यपर्याक्तराख्या सप्तकुल पर्वत विराजिते भारत किंपुरहारी रावृतभद्राश्वकेतु कमाल कर्मण कुर्वर्षाख्या नववर्षाणां मध्ये भरतवर्षे महासरोवराकार 50 कोटि योजन विस्तीर्ण भूमंडले लक्षयोजन विस्तीर्ण जंबोद्वीपे दंडकारण्ये प्रजापति क्षेत्रे कर्मभूमौ अवंति कुरुक्षेत्रादि समभूमध्यरेखायाः पूर्वदिग्भागे श्री आदिवराह क्षेत्रे मम अनेक जन्मसु इह जन्मनि च एतक्षणपर्यन्तं बाल्य यौवन कौमारवार्धिकेषु रहसि प्रकाशे च आवृत्त अनावृत्त महापातकादि समस्त दुर्दक्ष्यार्थं दशपूर्वेषां दशापरेषां मत्वंशानां मातृवंशानां सर्वेषां पितॄणां कुम्भीपाकलोहितदामासङ्गातव कालसूत्रादि विदेभ्यो महाघोरेभ्यो नरकेभ्यः उत्तीर्य तरे सूर्यमण्डलपर्यन्तं कुतराशीर्वर्ष सहस्रावसाने एकैकतिलापग्रहणक्रमेण सर्वराष्ट्रसंहितकाले श्रीहरिलोके निवासिद्ध्यर्थं त्रीनियुताग्निष्ठामद्राप्ताप्तोर्याम शान्तवनवाजपेयपौण्डरीकाश्वमेधादि चतकृत पुण्यफलाभात्यर्थं आमोद प्रमोद सम्मोद वैकुण्ठाख्यलोकेषु सालोक्य सारूप्य सामीप्य सायुज्य चतुर्विधपोक्षमसिद्धर्थं परव्यूह अन्तर्याम्यर्चावतारस्तुरूपरुणमयी भृग्वादिभिर्मन्वादिविद्युविशिष्टादियुक्तग्रह कन्यादानकल्पोक्त कन्यादान महादानं करिष्ये अस्य श्रीमदादि नारायणस्य अनेककोटि ब्रह्माण्ड नायकस्य अनंत कल्याण गुणगण गांभीर्यस्य दिव्यमंगल विग्रहस्य शंखचक्र गला पद्मांकित
कोटिसूर्यप्रकाशकस्य श्रीमतो वैकुण्ठनायकस्य श्रीमद्वैखानस आगमोक्तप्रकारेण आङ्गीरस बालहस्पत्य भारद्वाज त्रयार्षेय प्रवरान्वित भारद्वाज गोत्रोद्भवस्य परव्यूह अन्तर्यामि अर्चावताररूपस्य श्रीमहाविष्णोः परब्रह्मणो नप्त्रीम् आङ्गीरस बालहस्पत्य भारद्वाज त्रयार्षेय प्रवरान्वित भारद्वाज गोत्रोद्भवस्य जगत्कारणभूतस्य मूलप्रकृति स्वकीयमानस्य त्रिगुणात्मकस्य गुणत्रयकर्मणो ख्यातिवशात् उत्पत्तिस्थितिलय कारणभूतस्य श्रीमहाविष्णोः परवासुदेवशम्नः पौत्राय आङ्गीरस बालहस्पत्य भारद्वाज त्रयार्षेय प्रवरान्वित भारद्वाज गोत्रोद्भवस्य समस्त देवतागण निकुट मकुट मणिगण विजृम्भित पादारविन्दस्य श्रीमहाविष्णोः आदिनारायणशरणः पुत्राय आङ्गीरस बालहस्पत्य भारद्वाज त्रयार्षेय प्रवरान्वित भारद्वाज गोत्रोद्भवाय भक्तलोक परिपालनाय किरीटहार केयूर दिव्याभरणभूषिताय कौस्तुभालङ्कृताय दिव्यपीताम्बरधराय निजावताराय स्वर्णगरुडवाहनारूढाय अचिन्त्य दिव्याद्भुत नित्ययौवन स्वभावलावण्य तेजो रत्नाकराय अखिल शाखाध्यायिनो श्रवण नक्षत्रे मकर रासु जाताय श्री श्रीनिवास स्वामी परब्रह्मणे वराय ऋग्यजसामधर्वण सकल वेदाध्यायिनीं भार्गवच्चवनाप्नुवान और्वैदल पंचार्षे प्रदानित भार्गवसगोत्रोद्भवीं सर्वालंकारवतीं सर्वांगना संसेवित पादारविन्दां श्री महाविष्णोः वक्षस्थल निवासिनीं अनन्तगुणात्मिकां भुगो संकल्पतनीयां भार्गवीं उत्तर फल्गुनी नक्षत्रे कन्या रासु जातायां श्री श्रीदेवी नाम्नीं इमां कन्यां ऋणीद्वमे दास्यामि ऋग्यजुस्सामधर्वण सकल वेदाध्यायिनीं काश्यपावत्सारणैर्ध्रवत्रयार्षे प्रदानित काश्यपसगोत्रोद्भवीं सर्वालङ्कारवतीं सर्वाङ्गना संसेवित पादारविन्दां श्री महाविष्णोः अत्यंत मनोहरीं कश्यप प्रजापतेः संकल्पतनीयां काश्यपीं रेवती नक्षत्रे मीनरासु जातायां श्री भूदेवी नाम्नीं इमां कन्यां ऋणीद्वमे दास्यामि कन्यां कनकसम्पन्नां कनकाभरणेरुतां दास्यां विष्णुमेतुभ्यं ब्रह्मलोकं जिगीर्षया सालङ्कृतां मां साध्वीं सुशीलाय सुमेधसे यतोऽहं प्रेक्ष्यामि सर्वकाम्यार्थसिद्धये विश्वम्भरा विश्वरूपा सद्गुणस्वरदेवताः इमां कन्यां प्रदास्यामि प्रीणातु कमलावतीः कन्यादानसमुहूर्तोऽस्ति भवन्तो महान्तो न गृह्णन्तु सुमुहूर्तोऽस्तु
तन्त्रयो वेद अन्वसृज्यन्ताम् तान् हस्ते कुरुता अथा सीता सावित्री सुमङ्गलीर्यं वधोरिमागं समेतवत्सताम् सौभाग्यमत्वै तत्त्वायादास्तं विपरेदनाम् श्रिये जातः श्रियानिर्याय श्रियम्बयोचरदृभ्यो दाति श्रियम्बसानामृतत्तमायन् भवन्ति सत्या समिधां दद्रौ माङ्गल्यं तन्तुनानेन लोकरक्षणहेतवे कण्ठे भद्रां शुभगे रक्षत्वं भवनत्रयम् माङ्गल्यधारणसमुहूर्तोऽस्ति भवन्तो महान्तो न गृह्णन्तु सुमुहूर्तोऽस्तु सुप्रतिष्ठितमस्तु प्रजापतिस्तोमगं राजानमसृजत तन्त्रयो वेद अन्वसृज्यन्ताम् तान् हस्ते कुरुताम् अथा सीता सावित्री सुमङ्गलीर्यं मधोरिमागं समेतवस्यता सौभाग्यमत्वै दत्त्वायादास्तं विपरेतना मेदिनी देवी वसुन्धरा स्यादुरा देवी वासवीः ब्रह्मवर्चसः पितॄणां श्रोत्रं चक्षुर्मणः माङ्गल्यं तन्तुनानेन लोकरक्षणहेतवे कण्ठे भद्रां शुभगे रक्षत्वं भवनत्रयम् माङ्गल्यधारणसमुहूर्तोऽस्ति भवन्तो महान्तो न गृह्णन्तु सुमुहूर्तोऽस्तु सुप्रतिष्ठितमस्तु स्वाहा इममेव वसुराजगे स्वाहा तत्त्वाय ब्रह्मणा वन्दमानस्ताशाः तेजमानोर्भिः अहेडमानवर्णे हवोषिमान आयुः प्रमोषि स्वाहा तन्नोऽग्नेवर्णस्य विद्वान् देवस्य देवया श्रेष्ठाः यजिष्ठो वनितमसो जान विश्वाद्वेषां च प्रमुत्य स्वाहा तन्नोऽग्नेमो भवति नेदस्यावसो व्यष्टौ अवयक्ष्णवर्णं ब्राणो विहिमृडिकं सोहोनेदि स्वाहा तमग्ने अयास्यासन्मनसा इतः
हयासन् हव्यमूषेयानो देवे जग स्वाहा ओम भू स्वाहा ओम भू स्वाहा ओम स्व स्वाहा ओम भूर्भुवः स्व स्वाहा अजय नमः स्वाहा नमते नमः स्वाहा सरस्ते नमः स्वाहा देवदेवताप्रासाभिः ओम भूतिविरक्तष्टायां स्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं लाजहोमं होष्ये अजय नमः स्वाहा नमते नमः स्वाहा सरस्ते नमः स्वाहा देवदेवताप्रसवा इमां लाजान्ते आज्यमभिगार्य इमां लाजानापामे समृद्धिकरणान् मम तुभ्यन्तसंवरणां सदग्निरणमन्यतां यन्नार्यवविरोधे अग्नौ लाजानवन्ति दीर्घायुरस्थिरेपतिरेदन्तां ज्ञातया मम स्वाहा उदायुषा स्वायुषोदयनागमृषेणोत्तर्जन्यस्य पुष्पेण दस्तामृतागम् अनु विश्वावदत्तया विजम्धारावदन्यायव अतिगाहे महेद्विषः इमां राजानवपामे समृद्धिकरणान् मम तुभ्यन्तसंवरणां सदग्निरणमन्यतां यन्नार्यवविरोधे अग्नौ लाजानवन्ति दीर्घायुरस्थिरेपतिरेदन्तां ज्ञातया मम स्वाहा उदायुषा स्वायुषोरोहितेनागमृषेणोत्तर्जन्यस्य पुष्पेण दस्तामृतागम् अनु विश्वावदत्तया विजम्धारावदन्यायव अतिगाहे महेद्विषः इमां लाजानवपामे समृद्धिकरणान् मम तुभ्यन्तसंवरणां सदग्निरणमन्यतां यन्नार्यवब्रूते अग्नौ लाजानवन्ति दीर्घायुरस्थिरेपतिरेदन्तां ज्ञातया मम स्वाहा उदायुषा स्वायुषोरोहितेनागमृषेणोत्तर्जन्यस्य पुष्पेण दस्तामृतागम् अनु विश्वावदत्तया विजम्धारावदन्यायव अधिगाहे महेद्विषः ओम भू स्वाहा ओम भू स्वाहा ओम स्व स्वाहा ओम भूर्भुवः स्व स्वाहा दैनमगस्था नुदैनमगस्था स्वस्तेनमगस्था देवदेवताप्रासाभिः ओम भूतिविरक्तष्टायां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं सर्वप्रायश्चार्थमतो देवादिवैष्णवं होष्ये दैनमुनिस्वा नुदैनमुनिस्वा सरस्तेनमुनिस्वा देवदेवताप्रसवा अतो देवावन्तरदविष्णुचक्रमे दिव्यास्तां विस्वाहा इदं विष्णुचक्रमे त्रयधानि देवदं समो नमस्वां त्रये स्वाहा त्रीणिपदाचक्रमे विष्णुगोपादाभ्यां धर्मान् धारयन् स्वाहा विष्णोः कर्माणि विस्तृतः वरदानसेन्द्रस्य जसखा स्वाहा तद्विष्णोः परमं पदं सदा संस्वरः दिव्यचक्षादग स्वाहा तद्यप्रासविनवोजाध्रुवं दशुन्ते विष्णोरत्रं पदग स्वाहा ओम भू स्वाहा ओम भू स्वाहा ओम स्व स्वाहा ओम भूर्भुवः स्व स्वाहा तेनमगस्था नुतेनमगस्था स्वस्तेनमगस्था देवदेवताप्रासाभिः ओम भूतिविरक्तष्टायां स्यां श्रीनिवासस्वामिनः कर्मसाफलितं पृष्ठातन्त्रं करिष्ये ऐतेनमुनिस्वा नुतेनमुनिस्वा सरस्तेनमुनिस्वा देवदेवताप्रसवा यदस्य करुणातीर्थमिद्यानेन महाकरम् अग्निष्ठार्थं करोतु स्वाहा अग्नेः षष्ठकृते स्वतावतेनां कामानां समुद्रत्रे स्वाहा अग्नेः स्वाग्ने नाराय स्वाहा अग्नेनपदे स्वाहा प्रियापदे स्वाहा इन्द्राय स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा सर्वाभ्यो दुराभ्यः स्वाहा सर्वत्रैवादिष्टं सर्वत्रैवानादिष्टं देवतमस्मै स्वाहा अग्नेः षष्ठकृते स्वाहा वास्तवदे नमो वास्तवदे स्वाहा जन्मात्मनम् इन्दाभोदग्निस्तत्नराः जातवेदावचस्मै स्वाहा पुनरग्निचक्षुरात्मनेन्द्रबृहस्पतिः पणन्वेश्वाजं जक्षात्मक्षो स्वाहा इष्टेभ्य स्वाहा वशिष्ठेभ्य स्वाहा भीषणदृष्टे स्वाहा निष्कृते स्वाहा देवराध्यै स्वाहा देवीभ्य स्वाहा तनूभ्य स्वाहा वृद्धै स्वाहा समृद्धै स्वाहा सर्वसमृद्धै स्वाहा आश्रावितमत्याश्रावितं षट्कुटमत्युक्तं च यज्ञे अतिरिक्तं कर्मणे क्षेणमग्नपर्वाणि प्रज्ञेतकल्पयन् स्वाहा कदादेवान् स्वाहा तेजोस्तेजमय दे स्वाहा यमस्देवं त्यर्म बाय स्वाहा सूर्यस्दे में चक्षु में बाय स्वाहा समस्दे में चित्त में बाय स्वाहा वायोधि में प्राणान में बाय स्वाहा ब्रह्मणादि में बुद्धि में बाय स्वाहा सप्तते अग्नि समित सप्तिफा सप्त सप्ताम प्रियाणि सप्तहोत्रा सप्तात्वान्ति सप्तयोनि रावण स्वागतेन स्वाहा अग्निर्भुक्तं वेदिर्भुक्तं देवर्भुक्तं बुद्धिर्भुक्तं वोषधं सुन्दरास्य जीर्णम् अग्निजीर्णं वेदजीर्णं देवजीर्णं पृथिवीजीर्णं वोषधोनस्पतिं दर्भास्य जीर्णं स्वाहा समन्तां भवेशावतेन समादित्ये ऋषिविस्समरुद्भिः समिन्द्रेण विश्वेभिर्देवेभिरन्तां दिव्यं नभो गच्छति यत्स्वाहा सप्तते अग्ने समिदसुप्तेक्वा सप्तश सप्ताम प्रियाणि सप्तहोत्राः सप्तधात्वा इन्दी सप्तयोनिरावृणस्वागतेन स्वाहा अग्निस्त्रिपदो वेदस्त्रिपदो देवस्त्रिपदो हृदयस्त्रिपदो
ब्रह्माद्यास्तृप्यन्ताम् ओषधं देहविदः प्रासावीः पवित्रमसि पवित्रं मे भूयात् स्वाहा पूर्णमसि पूर्णं मे भूयात् स्वाहा क्षमक्षतेजो मे क्षमा मे दक्षिणता विष्णुसर्वसि पश्चिमता विष्णुसर्वसि प्राच्यां विष्णुसर्वसि सर्वान् समूह्य ग्रन्थिं विसृज्य अद्भिः प्रोक्ष आप्यायन्त्वामिति जुहोति आप्यायन्त्वा मा भवोषधयो मरुदां प्रषदयश्च दिवं गच्छदतो नरुष्टिमेरे स्वाहा शुद्ध्यन्तां देवसदनं भूतिस्माते लभते नित्यगं सर्वयज्ञकृतं भवेत् अग्निमारुतयोद्भूतिः आदित्यः सोमो नमः त्र्यायुषं जमदग्ने कश्यपस्य त्र्यायुषं यद्देवानां त्र्यायुषं तन्मे त्र्यायुषं दीर्घायुत्वाय दीर्घायुत्वाय बलाय शताय सदञ्च वर्तसे त्र्यायुषम् आपोहिष्टामयो भुवस्तानवूर्यदादना महेरणाय चिक्षे योपश्वदमोर्दस्तस्य भार्यतेन उषदीर्यो मात्रः तस्मारङ्गमापो शिक्ष्याय जन्मधा आपो जनेथा जनः प्रत्येज्ञेनाहं देवस्य भूयासं प्रत्येज्ञेवत्यस्तेनाहं वर्तस्य भूयासं प्रत्येज्ञे हरस्तेनाहं हरस्ते भूयासं मयि मेधां मे प्रजां मे यज्ञस्तेजो दातु मयि मेधां मे प्रजां मे इन्द्रियं दातु मयि मेधां मे प्रजां मे सूर्योद्भ्राजो दातु जोक्षसूर्यं दृशे यवदगान् मातोर्नवाः दुभ्राजमानस्थिरस्य मध्या समावृषभोरोदाक्षसूर्यो प्रसन्मनसा पुनातु ओं च मे सदस्य मे यज्ञोपते नमश्च यत्येह ननं तस्मै द्रवित्तेन तस्मै ते नमः बालकदम्बा च तम्बा सतीनम्बा पुष्पैनम्बा होत्रैनम्बा दत्तारभाग्ये जातवेशं भगवान् प्रज्वलितो नमः स्वभावात् करोमि यद्य सकलं परस्मै श्रीमन्नारायणायेति समर्पयामि ब्रह्मणे नमः सोमाय नमः यथास्थानं निवेदयामि अग्निपुरुषाय नमः गुरोभारं निवेदयामि आद्योभारं निवेदयामि अग्निम् आदित्यं प्रगच्छामि सर्वं श्रीभुवनीलासमे श्रीनिवास अर्पणमस्तु।
పిడికిట తలంబ్రాల పెండ్లి కూతురు, పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వీనే పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వీనే పెండ్లి కూతురు. సిగ్గుబడి పెండ్లి కూతురు, పేరంటాండ్ల నడిమి పెండ్లి కూతురు, విభు పేరు పుచ్చ సిగ్గుబడి పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వీనే పెండ్లి కూతురు. బిరుదు పెండెము పెట్టే పెండ్లి కూతురు, నెర బిరుదు మగని కంటే పెండ్లి కూతురు. బిరుదు పెండెము పెట్టే పెండ్లి కూతురు, నెర బిరుదు మగని కంటే పెండ్లి కూతురు. తిరిదూరినప్పుడే పెండ్లి కూతురు, పతి పెరరేచి నిదివో పెండ్లి కూతురు. తిరిదూరినప్పుడే పెండ్లి కూతురు, పతి పెరరేచి నిదివో పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వీనే పెండ్లి కూతురు. నమో